श्रीगणेशाय नमः। अथ श्रीपञ्चमुखी हनुमत् हृदयस्तोत्रम्। नमो वायुपुत्राय पञ्चवक्त्राय ते नमः। नमोऽस्तु दीर्घबालाय राक्षसान्तकराय च। वज्रदेह नमस्तुभ्यं सताननमदापः। सीता सन्तोषकर्ण नमो राघव किंकरा। सृष्टिप्रवर्तक नमो महास्थित नमो नमः। कलाकाष्ठस्वरूपाय मास संवत्सरात्मका। नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे। सर्वरम्भावनचर अशोकवननासिका। नमो कैलासनिलया मलयाचलसंश्रया। नमो रावणनाशाय इन्द्रजिद्वधकारिणे। महादेवात्मक नमो नमो वायुतनुद्भव। नमः सुग्रीव सचिव सीता सन्तोषकारुणा। समुद्रोल्लङ्घन नमो सौमित्रेः प्राणदायका। महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः। दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः। छायाग्रह हर नमो वरसौम्यमुखेक्षण। सर्वदेव सुसंसेव्य मुनिसंघ नमस्कृत। अर्जुन ध्वज संवास कृष्णार्जुन सुपूजिता। धर्मार्थ काम मोक्षाख्य पुरुषार्थ प्रवर्तका। ब्रह्मास्त्रबन्ध भगवन् आतासुरनायक। भक्तकल्प महाभुज भूतवेतालनाशक। दुष्टग्रहरानन्त वासुदेव नमोऽस्तु ते। श्रीरामकार्ये चतुर पार्वती गर्भसम्भव। नमः पम्पावनचर ऋष्यमूककृतालया। धान्यमाली सापहर कालनेमीनबर्हण। सुवर्चला प्राणनाथ रामचन्द्रपरायण। नमो वर्गस्वरूपाय वर्णनीय गुणोदया। वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम्। इति ते कथितं देवी हृदयं हनुमता। हृदयं श्रीहनुमतः। सर्वसम्पत्करं पुण्यं सर्वसौख्यविवर्धनं। दुष्टभूतग्रहहरं क्षयापस्मारनाशकं। यस्त्वात्मनियमो भक्त्या वायुसूनोः सुमङ्गलं। हृदयं पठते नित्यं सा ब्रह्मसदृशो भवेत्। अजप्तं हृदयं य इमं मन्त्रं जपति मानवः। सा दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परम्। इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां पत्रति। महर्षेर्गौतमात् पूर्वं मया प्राप्तमिदं मुने। तन्मया प्रहितं सर्वं शिष्यवात्सल्यकारणात्। नमो वायुपुत्राय पञ्चवक्त्राय ते नमः। नमोऽस्तु दीर्घबालाय राक्षसान्तकराय च। वज्रदेह नमस्तुभ्यं सताननमदापः। सीता सन्तोषकर्ण नमो राघव किंकरा। सृष्टिप्रवर्तक नमो महास्थित नमो नमः। कलाकाष्ठस्वरूपाय मास संवत्सरात्मका। नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे। सर्वरम्भावनचर अशोकवननासिका नमो कैलासनिलया मलयाचलसंश्रया। नमो रावणनाशाय इन्द्रजिद्वधकारिणे। महादेवात्मक नमो नमो वायुतनुद्भव नमः सुग्रीव सचिव सीता सन्तोषकारण। समुद्रोल्लंघन नमो सौमित्रेः प्राणदायका महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः। दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः। छायाग्रह हर नमो वरसौम्यमुखेक्षण। सर्वदेव सुसंसेव्य मुनिसंघ नमस्कृत। अर्जुन ध्वज संवास कृष्णार्जुन सुपूजिता। धर्मार्थ काम मोक्षाख्य पुरुषार्थ प्रवर्तका। ब्रह्मास्त्रबंध भगवन् आहतासुरनायक। भक्तकल्प महाभुज भूतवेतालनाशक। दुष्टग्रह हरानंत वासुदेव नमोस्तुते। श्रीराम कार्ये चतुर पार्वती गर्भ संभव नमः पंपावनचर ऋष्यमूक कृतालया। धान्यमाली सापहरा कालनेमी बर्हणा। सुवर्चिला प्राणनाथ रामचंद्र परायण। नमो वर्गस्वरूपाय वर्णनीय गुणोदया। वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम् इति ते कथितं देवी हृदयं हनुमता। हृदयं श्रीहनुमतः। सर्वसम्पत्करं पुण्यं सर्वसौख्यविवर्धनं दुष्टभूतग्रहहरं क्षयापस्मारनाशकं। यस्त्वात्मनियमो भक्त्या वायुसूनोः सुमङ्गलं हृदयं पठते नित्यं सा ब्रह्मसदृशो भवेत्। अजप्तं हृदयं य इमं मन्त्रं जपति मानवः सा दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परं। इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां पत्रति। महर्षेर्गौतमात् पूर्वं मया प्राप्तमिदं मुने। तन्मया प्रहितं सर्वं शिष्यवात्सल्यकारणात्। नमो वायुपुत्राय पञ्चवक्त्राय ते नमः। नमोऽस्तु दीर्घबालाय राक्षसान्तकराय च। वज्रदेह नमस्तुभ्यं सताननमदापः। सीता सन्तोषकर्ण नमो राघव किङ्करा। सृष्टिप्रवर्तक नमो महास्थित नमो नमः। कलाकाष्ठस्वरूपाय माससंवत्सरात्मका। नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे। सर्वरम्भावनचर अशोकवननासिका। नमो कैलासनिलया मलयाचलसंश्रया। नमो रावणनाशाय इन्द्रजिद्वधकारिणे। महादेवात्मक नमो नमो वायुतनुद्भव नमः सुग्रीव सचिव सीता सन्तोषकारण। समुद्रोल्लंघन नमो सौमित्रेः प्राणदायका। महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः। दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः। छायाग्रह हर नमो। वरसौम्यमुखेक्षणा सर्वदेव सुसंसेव्य मुनिसङ्घनमस्कृत अर्जुनध्वजसंवास कृष्णार्जुनसुपूजिता धर्मार्थकाममोक्षाख्य पुरुषार्थप्रवर्तका ब्रह्मास्त्रबन्ध भगवन् आहतासुरनायक भक्तकल्पमहाभुज भूतवेतालनाशक दुष्टग्रहहरानन्त वासुदेव नमोऽस्तु ते। श्रीरामकार्ये चतुर पार्वती गर्भसम्भव नमः पम्पावनचर ऋष्यमूककृतालया धान्यमाली सापहर कालनेमीनबर्हण सुवर्चिला प्राणनाथ रामचन्द्रपरायण नमो वर्गस्वरूपाय वर्णनीयगुणोदया वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम् इति ते कथितं देवी हृदयं हनुमता हृदयं श्रीहनुमतः। सर्वसम्पत्करं पुण्यं सर्वसौख्यविवर्धनं दुष्टभूतग्रहहरं क्षयापस्मारनाशकं यस्त्वात्मनियमो भक्त्या वायुसूनोः सुमङ्गलं हृदयं पठते नित्यं सा ब्रह्मसदृशो भवेत्। अजप्तं हृदयं य इमं मन्त्रं जपति मानवः सा दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परं इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां पत्रति। महर्षेर्गौतमात् पूर्वं मया प्राप्तमिदं मुने तन्मया प्रहितं सर्वं शिष्यवात्सल्यकारणात्। नमो वायुपुत्राय पञ्चवक्त्राय ते नमः। नमोऽस्तु दीर्घबालाय राक्षसान्तकराय च। वज्रदेह नमस्तुभ्यं सताननमदापः सीतासन्तोषकर्ण नमो राघव किङ्करा। सृष्टिप्रवर्तक नमो महास्थित नमो नमः। कलाकाष्ठस्वरूपाय माससंवत्सरात्मका नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे सर्वरम्भावनचर अशोकवननासिका नमो कैलासनिलया मलयाचलसंश्रया नमो रावणनाशाय इन्द्रजिद्वधकारिणे। महादेवात्मक नमो नमो वायुतनुद्भव नमः सुग्रीवसचिव सीतासन्तोषकारण। समुद्रोल्लङ्घन नमो सौमित्रेः प्राणदायका महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः। दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः। छायाग्रह हर नमो वरसौम्यमुखेक्षण सर्वदेव सुसंसेव्य मुनिसङ्घनमस्कृत अर्जुनध्वजसंवास कृष्णार्जुनसुपूजिता धर्मार्थकाममोक्षाख्य पुरुषार्थप्रवर्तका ब्रह्मास्त्रबन्ध भगवन् आहतासुरनायक भक्तकल्पमहाभुज भूतवेतालनाशक दुष्टग्रहहरानन्त वासुदेव नमोऽस्तु ते। श्रीरामकार्ये चतुर पार्वती गर्भसम्भव नमः पम्पावनचर ऋष्यमूककृतालया धान्यमाली सापहर कालनेमीनबर्हण सुवर्चिला प्राणनाथ रामचन्द्रपरायण। नमो वर्गस्वरूपाय वर्णनीयगुणोदया वरिष्ठाय नमस्तुभ्यं वेदरूपे नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम् इति ते कथितं देवी हृदयं हनुमता, हृदयं श्रीहनुमतः। सर्वसम्पत्करं पुण्यं सर्वसौख्यविवर्धनं दुष्टभूतग्रहहरं क्षयापस्मारनाशकं यस्त्वात्मनियमो भक्त्या वायुसूनोः सुमङ्गलं हृदयं पठते नित्यं सा ब्रह्मसदृशो भवेत्। अरक्तं हृदयं य इमं मन्त्रं जपति मानवः सा दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परम् इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां पत्रति। महर्षेर्गौतमात् पूर्वं मया प्राप्तमिदं मुने तन्मया प्रहितं सर्वं शिष्यवात्सल्यकारणात्। नमो वायुपुत्राय पञ्चवक्त्राय ते नमः। नमोऽस्तु दीर्घबालाय राक्षसान्तकराय च। वज्रदेह नमस्तुभ्यं सताननमदापः सीतासन्तोषकर्ण नमो राघव किङ्करा। सृष्टिप्रवर्तक नमो महास्थित नमो नमः। कलाकाष्ठस्वरूपाय माससंवत्सरात्मका नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे सर्वरम्भावनचर अशोकवननाशिका। नमो कैलासनिलया मलयाचलसंश्रया नमो रावणनाशाय इन्द्रजिद्वधकारिणे। महादेवात्मक नमो नमो वायुतनुद्भव नमः सुग्रीवसचिव सीतासन्तोषकारण। समुद्रोल्लङ्घन नमो सौमित्रेः प्राणदायक महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः। दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः। छायाग्रह हर नमो वरसौम्यमुखेक्षण। सर्वदेव सुसंसेव्य मुनिसङ्घ नमस्कृत अर्जुनध्वजसंवास कृष्णार्जुन सुपूजिता। धर्मार्थकामोक्षाख्य पुरुषार्थप्रवर्तका ब्रह्मास्त्रबन्ध भगवन् आहतासुरनायक। भक्तकल्पमहाभुज भूतैतालनाशक दुष्टग्रहहरानन्त वासुदेव नमोऽस्तु ते। श्रीरामकार्ये चतुर पार्वती गर्भसम्भव नमः पम्पावनचर ऋष्यमूककृतालया। धान्यमाली सापहर कालनेमी निबर्हण सुवर्चला प्राणनाथ रामचन्द्रपरायण। नमो वर्गस्वरूपाय वर्णनीयगुणोदया वरिष्ठाय नमस्तुभ्यं वेदरूपे नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम् इति ते कथितं देवी हृदयं हनुमता, हृदयं श्रीहनुमतः। सर्वसम्पत्करं पुण्यं सर्वसौख्यविवर्धनं दुष्टभूतग्रहहरं क्षयापस्मारनाशकं। यस्त्वात्मनियमो भक्त्या वायुसूनोः सुमङ्गलं हृदयं पठते नित्यं सा ब्रह्मसदृशो भवेत्। अजप्तं हृदयं य इमं मन्त्रं जपति मानवः सा दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परं इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां पत्रति। महर्षेर्गौतमात् पूर्वं मया प्राप्तमिदं मुने तन्मया प्रहितं सर्वं शिष्यवात्सल्यकारणात्। नमो वायुपुत्राय पञ्चवक्त्राय ते नमः। नमोऽस्तु दीर्घबालाय राक्षसान्तकराय च। वज्रदेह नमस्तुभ्यं सताननमदापः सीतासन्तोषकर्ण नमो राघव किङ्कर। सृष्टिप्रवर्तक नमो महास्थित नमो नमः। कलाकाष्ठस्वरूपाय माससंवत्सरात्मका नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे सर्वरम्भावनचर अशोकवननासिका। नमो कैलासनिलया मलयाचलसंश्रया नमो रावणनाशाय इन्द्रजिद्वधकारिणे। महादेवात्मक नमो नमो वायुतनुद्भव नमः सुग्रीवसचिव सीतासन्तोषकारणा। समुद्रोल्लङ्घन नमो सौमित्रेः प्राणदायका महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः। दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः। छायाग्रह हर नमो वरसौम्यमुखेक्षण। सर्वदेव सुसंसेव्य मुनिसङ्घ नमस्कृत। अर्जुनध्वजसंवास कृष्णार्जुन सुपूजिता। धर्मार्थकाममोक्षाख्य पुरुषार्थप्रवर्तका ब्रह्मास्त्रबन्ध भगवन् आतासुरनायक। भक्तकल्पमहाभुज भूतैतालनाशक दुष्टग्रहरानन्त वासुदेव नमोऽस्तु ते। श्रीरामकार्ये चतुर पार्वती गर्भसम्भव नमः पम्पावनचर ऋष्यमूककृतालया। धान्यमाली सापहर कालनेमीनबर्हण सुवर्चला प्राणनाथ रामचन्द्रपरायण। नमो वर्गस्वरूपाय वर्णनीयगुणोदया वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम् इति ते कथितं देवी हृदयं हनुमता। हृदयं श्रीहनुमतः। सर्वसम्पत्करं पुण्यं सर्वसौख्यविवर्धनं दुष्टभूतग्रहहरं क्षयापस्मारनाशकं। यस्त्वात्मनियमो भक्त्या वायुसूनोः सुमङ्गलं हृदयं पठते नित्यं सा ब्रह्मसदृशो भवेत्। अजप्तं हृदयं य इमं मन्त्रं जपति मानवः सा दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परं इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां पत्रति। महर्षेर्गौतमात् पूर्वं मया प्राप्तमिदं मुने तन्मया प्रहितं सर्वं शिष्यवात्सल्यकारणात्। नमो वायुपुत्राय पञ्चवक्त्राय ते नमः। नमोऽस्तु दीर्घबालाय राक्षसान्तकराय च। वज्रदेह नमस्तुभ्यं सताननमदापह सीता सन्तोषकर्ण नमो राघव किंकरा। सृष्टिप्रवर्तक नमो महास्थित नमो नमः कलाकाष्ठस्वरूपाय मास संवत्सरात्मका। नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे सर्वरम्भावनचर अशोकवननासिका। नमो कैलासनिलया मलयाचलसंश्रया नमो रावणनाशाय इन्द्रजिद्वधकारिणे। महादेवात्मक नमो नमो वायुतनुद्भव नमः सुग्रीव सचिव सीता सन्तोषकारण। समुद्रोल्लंघन नमो सौमित्रेः प्राणदायका महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः। दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः छायाग्रह हर नमो वरसौम्यमुखेक्षण। सर्वदेव सुसंसेव्य मुनिसंघ नमस्कृत अर्जुन ध्वज संवास कृष्णार्जुन सुपूजिता। धर्मार्थ काम मोक्षाख्य पुरुषार्थ प्रवर्तका ब्रह्मास्त्रबंध भगवन् आतासुरनायक। भक्तकल्प महाभुज भूतवेतालनाशक दुष्टग्रह हरानंत वासुदेव नमोस्तुते। श्रीराम कार्ये चतुर पार्वती गर्भ संभव नमः पंपावनचर ऋष्यमूक कृतालया। धान्यमाली सापहरा कालनेमीन बर्हणा सुवर्चला प्राणनाथ रामचंद्र परायण। नमो वर्गस्वरूपाय वर्णनीय गुणोदया वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम् इति ते कथितं देवी हृदयं हनुमता हृदयं श्रीहनुमतः। सर्वसम्पत्करं पुण्यं सर्वसौख्यविवर्धनं दुष्टभूतग्रहहरं क्षयापस्मारनाशकं। यस्त्वात्मनियमो भक्त्या वायुसूनोः सुमङ्गलं हृदयं पठते नित्यं सा ब्रह्मसदृशो भवेत्। अजप्तं हृदयं य इमं मन्त्रं जपति मानवः सा दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परं इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां पत्रति। महर्षेर्गौतमात् पूर्वं मया प्राप्तमिदं मुने तन्मया प्रहितं सर्वं शिष्यवात्सल्यकारणात्। नमो वायुपुत्राय पञ्चवक्त्राय ते नमः। नमोऽस्तु दीर्घबालाय राक्षसान्तकराय च। वज्रदेह नमस्तुभ्यं सताननमदापह सीता सन्तोषकर्ण नमो राघव किंकरा। सृष्टिप्रवर्तक नमो महास्थित नमो नमः कलाकाष्ठस्वरूपाय मास संवत्सरात्मका। नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे सर्वरम्भावनचर अशोकवननासिका। नमो कैलासनिलया मलयाचलसंश्रया नमो रावणनाशाय इन्द्रजिद्वधकारिणे। महादेवात्मक नमो नमो वायुतनुद्भव नमः सुग्रीव सचिव सीता सन्तोष कारण समुद्रोल्लंघन नमो सौमित्रेः प्राणदायक महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः। दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः। छायाग्रह हर नमो वरसौम्यमुखेक्षण सर्वदेव सुसंसेव्य मुनिसंघ नमस्कृत अर्जुनध्वज संवास कृष्णार्जुन सुपूजिता धर्मार्थ काम मोक्षाख्य पुरुषार्थ प्रवर्तका ब्रह्मास्त्रबंध भगवन् आतासुरनायक भक्तकल्प महाभुज भूतवेतालनाशक दुष्टग्रहरानन्त वासुदेव नमोस्तुते। श्रीराम कार्ये चतुर पार्वती गर्भ संभव नमः पंपावनचर ऋष्यमुख कृतालया धान्यमाली सापहर कालनेमी बर्हण सुवर्चला प्राणनाथ रामचंद्र परायण नमो वर्गस्वरूपाय वर्णनीय गुणोदया वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम् इति ते कथितं देवी हृदयं हनुमता हृदयं श्रीहनुमतः। सर्वसम्पत्करं पुण्यं सर्वसौख्यविवर्धनं दुष्टभूतग्रहहरं क्षयापस्मारनाशकं यस्त्वात्मनियमो भक्त्या वायुसूनोः सुमङ्गलं हृदयं पठते नित्यं सा ब्रह्मसदृशो भवेत्। अजप्तं हृदयं य इमं मन्त्रं जपति मानवः सा दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परं इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां पत्रति। महर्षेर्गौतमात् पूर्वं मया प्राप्तमिदं मुने तन्मया प्रहितं सर्वं शिष्यवात्सल्यकारणात्। नमो वायुपुत्राय पञ्चवक्त्राय ते नमः। नमोऽस्तु दीर्घबालाय राक्षसान्तकराय च। वज्रदेह नमस्तुभ्यं सताननमदापः सीता सन्तोषकर्ण नमो राघव किंकरा। सृष्टिप्रवर्तक नमो महास्थित नमो नमः। कलाकाष्ठस्वरूपाय माससंवत्सरात्मका नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे सर्वरम्भावनचर अशोकवननाशिका नमो कैलासनिलया मलयाचलसंश्रया नमो रावणनाशाय इन्द्रजिद्वधकारिणे। महादेवात्मक नमो नमो वायुतनुद्भव नमः सुग्रीव सचिव सीता सन्तोषकारण समुद्रोल्लंघन नमो सौमित्रेः प्राणदायक महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः। दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः। छायाग्रह हर नमो वरसौम्यमुखेक्षण सर्वदेव सुसंसेव्य मुनिसंघ नमस्कृत अर्जुनध्वज संवास कृष्णार्जुन सुपूजिता धर्मार्थ काम मोक्षाख्य पुरुषार्थ प्रवर्तका ब्रह्मास्त्रबंध भगवन् आतासुरनायक। भक्तकल्प महाभुज भूतवेतालनाशक दुष्टग्रह हरानंत वासुदेव नमोस्तुते। श्रीराम कार्ये चतुर पार्वती गर्भ संभव नमः पंपावनचर ऋष्यमुख कृतालया। धान्यमाली सापहर कालनेमीन बर्हण सुवर्चला प्राणनाथ रामचंद्र परायण। नमो वर्गस्वरूपाय वर्णनीय गुणोदया वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम् इति ते कथितं देवी हृदयं हनुमता हृदयं श्रीहनुमतः। सर्वसम्पत्करं पुण्यं सर्वसौख्यविवर्धनं दुष्टभूतग्रहहरं क्षयापस्मारनाशकं। यस्त्वात्मनियमो भक्त्या वायुसूनोः सुमङ्गलं हृदयं पठते नित्यं सा ब्रह्मसदृशो भवेत्। अजप्तं हृदयं य इमं मन्त्रं जपति मानवः सा दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परम् इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां पत्रति। महर्षेर्गौतमात् पूर्वं मया प्राप्तमिदं मुने तन्मया प्रहितं सर्वं शिष्यवात्सल्यकारणात्। नमो वायुपुत्राय पञ्चवक्त्राय ते नमः। नमोऽस्तु दीर्घबालाय राक्षसान्तकराय च। वज्रदेह नमस्तुभ्यं सताननमदापः सीतासन्तोषकर्ण नमो राघव किङ्करा। सृष्टिप्रवर्तक नमो महास्थित नमो नमः। कलाकाष्ठस्वरूपाय माससंवत्सरात्मका नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे सर्वरम्भावनचर अशोकवननाशका। नमो कैलासनिलया मलयाचलसंश्रया नमो रावणनाशाय इन्द्रजिद्वधकारिणे। महादेवात्मक नमो नमो वायुतनुद्भव नमः सुग्रीव सचिव सीतासन्तोषकारण। समुद्रोल्लङ्घन नमो सौमित्रेः प्राणदायक महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः। दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः। छायाग्रह हर नमो वरसौम्यमुखेक्षण। सर्वदेव सुसंसेव्य मुनिसङ्घ नमस्कृत अर्जुनध्वज संवास कृष्णार्जुन सुपूजिता। धर्मार्थकाममोक्षाख्य पुरुषार्थ प्रवर्तका ब्रह्मास्त्रबन्ध भगवन् आहतासुरनायक। भक्तकल्प महाभुज भूतवेतालनाशक दुष्टग्रह हरानंत वासुदेव नमोस्तुते। श्रीराम कार्ये चतुर पार्वती गर्भ संभव नमः पंपावनचर ऋष्यमुख कृतालया। धान्यमाली सापहर कालनेमीन बर्हण सुवर्चला प्राणनाथ रामचंद्र परायण। नमो वर्गस्वरूपाय वर्णनीय गुणोदया वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम् इति ते कथितं देवी हृदयं हनुमता हृदयं श्रीहनुमतः। सर्वसम्पत्करं पुण्यं सर्वसौख्यविवर्धनं दुष्टभूतग्रहहरं क्षयापस्मारनाशकं। यस्त्वात्मनियमो भक्त्या वायुसूनोः सुमङ्गलं हृदयं पठते नित्यं सा ब्रह्मसदृशो भवेत्। अजप्तं हृदयं य इमं मन्त्रं जपति मानवः सा दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परं इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां पत्रति। महर्षेर्गौतमात् पूर्वं मया प्राप्तमिदं मुने तन्मया प्रहितं सर्वं शिष्यवात्सल्यकारणात्। नमो वायुपुत्राय पञ्चवक्त्राय ते नमः। नमोऽस्तु दीर्घबालाय राक्षसान्तकराय च। वज्रदेह नमस्तुभ्यं सताननमदापः सीतासन्तोषकर्ण नमो राघव किङ्करा। सृष्टिप्रवर्तक नमो महास्थित नमो नमः। कलाकाष्ठस्वरूपाय माससंवत्सरात्मका नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे सर्वरम्भावनचर अशोकवननासिका। नमो कैलासनिलया मलयाचलसंश्रया नमो रावणनाशाय इन्द्रजिद्वधकारिणे। महादेवात्मक नमो नमो वायुतनुद्भव नमः सुग्रीवसचिव सीतासन्तोषकारणा। समुद्रोल्लङ्घन नमो सौमित्रेः प्राणदायका महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः। दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः। छायाग्रह हर नमो वरसौम्यमुखेक्षण सर्वदेव सुसंसेव्य मुनिसङ्घ नमस्कृत। अर्जुनध्वजसंवास कृष्णार्जुन सुपूजिता। धर्मार्थकाममोक्षाख्य पुरुषार्थप्रवर्तका ब्रह्मास्त्रबन्ध भगवन् आतासुरनायक। भक्तकल्पमहाभुज भूतवेतालनाशक दुष्टग्रहहरानन्त वासुदेव नमोऽस्तु ते। श्रीरामकार्ये चतुर पार्वती गर्भसम्भव नमः पम्पावनचर ऋष्यमूककृतालया। धान्यमाली सापहर कालनेमीनबर्हण सुवर्चला प्राणनाथ रामचन्द्रपरायण। नमो वर्गस्वरूपाय वर्णनीयगुणोदया वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम् इति ते कथितं देवी हृदयं हनुमता हृदयं श्रीहनुमतः। सर्वसम्पत्करं पुण्यं सर्वसौख्यविवर्धनं दुष्टभूतग्रहहरं क्षयापस्मारनाशकं। यस्त्वात्मनियमो भक्त्या वायुसूनोः सुमङ्गलं हृदयं पठते नित्यं सा ब्रह्मसदृशो भवेत्। अजप्तं हृदयं य इमं मन्त्रं जपति मानवः सा दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परम्। इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां पत्रति। महर्षेर्गौतमात् पूर्वं मया प्राप्तमिदं मुने। तन्मया प्रहितं सर्वं शिष्यवात्सल्यकारणात्।